पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणा संस्कृतविद्यापीठे आदर्शमहाविद्यालये साहित्यविभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अहं भवतां समेषां पुरस्तात् काव्यप्रकाशस्य रसस्वरूपविमर्शात्मकं पाठम् उपस्थापयामि। भवन्तः सर्वप्रथमं काव्यप्रकाशस्य प्रथमोल्लासे काव्यस्य स्वरूपं पठितवन्तः आसन्। तत्र काव्यस्वरूपं ममटेन यथा प्रतिपादितं यत् तददोषौ शब्दार्थौ सगुणावरणकृति पुनः क्वापि। अत्र काव्यलक्षणदलेऽस्मिन् शब्दार्थौ यत् पदं वर्तते तत् पदं विशेष्यभूतं वर्तते। अन्यानि च यानि त्रीणि पदानि वर्तन्ते अदोषौ सगुणौ अनलङ्कृति तानि विशेषणानि वर्तन्ते शब्दार्थयोः। ममटेन शब्दस्य चर्चा अर्थस्य चर्चा एतावता कृता वर्तते। इदानीं क्रमप्राप्तम् अदोषौ इति पदं वर्तते, तदनन्तरं सगुणौ इति पदं वर्तते, अनलङ्कृति इति पदं वर्तते। किन्तु मम्मटः एतत् सर्वं साम्प्रतं न निरूपयति। साम्प्रतं मम्मटः काव्यस्य भेदान् वितनोति। यतोहि काव्यं यद् वर्तते तत्तु धर्मिरूपं वर्तते। यावत्पर्यन्तं भवन्तः धर्मिणः काव्यस्य स्वरूपं तद्भेदांश्च न जानन्ति तावत्पर्यन्तं धर्माणां ज्ञानं भवितुं नार्हति। अतः साम्प्रतं मम्मटः प्रवर्तमानेऽस्मिन् पाठे काव्यभेदान् निरूपयति। यद्यपि भवन्तः इतः पूर्वं काव्यप्रकाशस्य प्रथमे उल्लासे पठितवन्तः आसन् काव्यस्य भेदान्, काव्यम् उत्तम मध्यम अधम भेदेन त्रिविधम् इति, तथापि काव्यस्य संख्या तावती एव नास्ति, तदधिकापि संख्या वर्तते काव्यस्य। अतः मम्मटः साम्प्रतं क्रमप्राप्तं काव्यभेदं निरूपयति प्रवर्तमानेन अनेन पाठेन। भवन्तः सावधानमनसा अमुं प्रसङ्गं जानन्तु। अविवक्षितवाच्यध्वनिभेदाः। मम्मटः काव्यभेदान् गणयति साम्प्रतं। मम्मटः अस्मिन् चतुर्थे उल्लासे ध्वनिकाव्यस्य भेदान् उपस्थापयति। तदनन्तरं पञ्चमे उल्लासे गुणीभूतस्य भेदान् उपस्थापयति। पुनश्च षष्ठे उल्लासे अधमकाव्यभेदान् निरूपयिष्यति। सर्वप्रथमं ध्वनिकाव्यप्रभेदो यथा अविवक्षितवाच्यो यस्तत्र वाच्यं भवेत् ध्वनौ अर्थान्तरे संक्रमितम् अत्यन्तं वा तिरस्कृतं। सर्वप्रथमं ध्वनिकाव्यं द्विविधं भवति, लक्षणामूलकम् अभिधामूलकं चेति। तत्राद्यम् अविवक्षितवाच्यम् अन्त्यं विवक्षितान्यपरवाच्यम् उच्यते। तत्र प्रागुक्तत्वात् अल्पविषयत्वाच्च प्रथमं लक्षणामूलकं ध्वनिं लक्षयित्वा विभजते। अविवक्षितं नाम अनुपयुक्तम् अन्वयायोग्यं वा वाच्यं वाच्योऽर्थो यत्र तादृशः यो ध्वनिः तत्र तस्मिन् ध्वनौ उत्तमे काव्ये वाच्यं वाच्योऽर्थः अर्थान्तरे वाच्यलक्ष्यसाधारणे अर्थे संक्रमितं परिणमितम् अत्यन्तं तिरस्कृतं त्यक्तं वा भवेत् इति कारिकार्थः। अत्र समासद्वयं भवितुमर्हति। अर्थान्तरसंक्रमितश्चासौ वाच्यश्च अर्थान्तरसंक्रमितवाच्यः तस्य तत्सम्बन्धित्वेन ध्वनिः अत्र कर्मधारय समासः। अथवा अर्थान्तरे संक्रमितं वाच्यम् अस्ति यस्य सोऽर्थान्तरसंक्रमितवाच्यः स चासो ध्वनिश्च अर्थान्तरसंक्रमितवाच्यध्वनिः। बहुव्रीहि समासः। अत्र अयम् अविवक्षितवाच्यः लक्षणामूलध्वनिः कथ्यते। अर्थात् न विवक्षितः वाच्योऽर्थः यत्र स अविवक्षितवाच्यः लक्षणायामेव वाच्यार्थो विवक्षितो न भवति इति। अर्थान्तरसंक्रमितवाच्यध्वनेः उदाहरणं त्वामस्मि वच्मि विदुषां समवायोऽत्र तिष्ठति आत्मीयां मतिमास्थाय स्थितिमत्र विदेहि तत्। अत्र विद्वत्सभां गच्छन्तं प्रति कस्यचित् आप्तस्य उक्तिरियम्। अस्मि इत्यस्मत् अर्थे अव्ययम्। पद्यस्मिन् यतः इति पदम् अध्याहार्यं वर्तते। यतोऽत्र विदुषाम् असाधारणज्ञानवतां समवायः एकवाक्यतापन्नः समवायः तिष्ठति। तस्मात् आत्मीयां स्वकीयां मतिम् आस्थाय अवलम्ब्य अत्र सावधानस्थितिं विधेहि कुरु इति त्वाम् उपदेशार्हम् अहम् आप्तः वच्मि उपदिशामि इत्यर्थः। अत्र हि वच्मि पदम् उपदेशरूपार्थे परिणमते स्वार्थं परित्यज्य। अतोत्र वच्मि
उपदिशामि इति लक्ष्यं तेन च हितसाधनं व्यङ्ग्यम्। एतस्य अर्थान्तरसंक्रमितवाच्यध्वनेः अन्यदपि उदाहरणं प्रदर्श्यते येन भवतां विषयेऽस्मिन् दृढः संस्कारः स्यात्। साम्प्रतं विश्वनाथस्य अर्थान्तरसंक्रमितवाच्यध्वनेः उदाहरणं यथा कदली कदली करभः करभः करिराजकरः करिराजकरः भुवनत्रितये पिबिभर्ति तुलामिदमूरुयुगं न च मूरुदृशः। अत्र द्वितीय कदल्यादिशब्दाः पुनरुक्तिदोषं जनयन्ति येन पद्यस्य अस्य अस्तित्वमेव समाप्यते। अतः कदल्यादिशब्दाः सामान्य कदल्यादिरूपे मुख्यार्थे बाधिताः जाड्यादिगुणविशिष्ट कदल्यादिरूपम् अर्थं बोधयन्ति। जाड्यादि अतिशयः व्यङ्ग्यम्। अर्थान्तरसंक्रमितवाच्यध्वनिः नास्ति प्रबन्धकाव्यं। प्रत्युत प्रबन्धकाव्ये यत्र तत्र उपनिबद्धाः ताः सूक्तयः यासां गभीरं पदमेव विदग्धपाठकान् चमत्करोति। एतासां सूक्तीनां चमत्कारः रसावेशस्य चमत्कारो न भवति। प्रत्युत गुम्फनवैचित्र्यात् अन्तर्निगूढ विवक्षितार्थ प्रतीतेः तादृशश्चमत्कारः। अत्यन्ततिरस्कृतवाच्यध्वनेः उदाहरणम् इदानीं मम्मटः लक्षणामूलकस्य अर्थात् अविवक्षितवाच्यस्य द्वितीयम् अत्यन्ततिरस्कृतवाच्यम् इत्याख्यं भेदं निरूपयति। यथा उपकृतं बहुतत्र किमुच्यते सुजनता प्रथिता भवता परं विदधीदृशमेव सदा सखे सुखितमा स्वततः सरदां सतम्। अत्र बहुभिः अपकारैः तप्यमानस्य कस्यचित् उक्तिरियं त्वया यद् बहु उपकृतं तत्र विषये किमुच्यते किं वाच्यं बहुत्वात् वक्तुं न शक्यते इत्यर्थः। भवता परं केवलं सुजनता प्रकटिता तथा च सौजन्य प्रयुक्त एव एतावानुपकारो न तु प्रत्युपकार लोभ प्रयुक्तः इति भाव। हे सखे ततः यस्मात् सुजनता प्रथिता तस्मात् ईदृशमेव सदा विदधत् कुर्वन् सरदां वर्षाणां सतं व्याप्य सुखितं सुखयुक्तं यथा स्यात् तथा आस्व तिष्ठ मुख्योर्थः। स च प्रकरणादिना बुद्धापकारी भावं प्रति बाधितः सन् विपरीतं लक्ष्यति। यथा उपकृतं अपकृतं सुजनता दुर्जनता सखे शत्रो सुखितं दुखितम् इति। विश्वनाथ दृशापि अत्यंत तिरस्कृत वाच्यध्वनेः उदाहरणं भवतां समीक्षां पुरस्तात् प्रदर्श्यते। निःश्वासान्ध इवादरसश्चन्द्रमा न प्रकाशते चन्द्रो न प्रकाशते एवं प्रतिभाति यत् आकाशे श्वासोच्छ्वासात् अन्धः एकः दर्पणः लम्बमानः तिष्ठति। अत्र अन्धशब्दः स्वमुख्यार्थे बाधितः वर्तते। स च एकमात्रं प्रकाशराहित्यस्य मलिनतायाः अवबोधको जातः। अतोऽत्र शब्दः स्वार्थस्य तिरस्कारं करोति अन्य पदार्थ सिद्धये तदा अत्यंत तिरस्कृत वाच्यध्वनिः। विवक्षित वाच्यध्वनेः भेदाः। इत्थं मम्मटः अविवक्षित वाच्यध्वनेः द्वौ भेदौ उक्त्वा साम्प्रतं विवक्षित वाच्यध्वनेः अभिधामूलध्वनेर्वा भेदान् अवतारयति। यथा विवक्षितं चान्यपरं वाच्यं यत्रापरस्तुषः कोऽप्यलक्ष्यक्रमव्यङ्ग्यो लक्ष्यव्यङ्ग्यक्रमः परः। विवक्षित वाच्यध्वनिरेव अभिधामूलध्वनिः। यत्र यस्मिन् ध्वनौ वाच्यं वाच्योऽर्थः विवक्षितं वाच्यतावच्छेदक रूपेण अन्वयबोधस्य विषयः अन्यपरं व्यङ्ग्योपसर्जनीभूतं च सः अपरः विवक्षितान्यपरवाच्यध्वनिः उच्यते। अस्य विवक्षित वाच्यध्वनेः अर्थात् अभिधामूलध्वनेः द्वौ भेदौ असंलक्ष्यक्रमव्यङ्ग्यः संलक्ष्यक्रमव्यङ्ग्यश्चेति। एतयोः यः असंलक्ष्यक्रमव्यङ्ग्यः स एव रसादिध्वनिः कथ्यते। संलक्ष्यक्रमव्यङ्ग्यश्च शब्दशक्त्युत्थ अर्थशक्त्युत्थ उभयशक्त्युत्थ भेदेन त्रिविधः। एतेषां भेदानां चर्चा अस्मिन्नेव प्रवर्तमाने चतुर्थे उल्लासे भविष्यति। असंलक्ष्यक्रमव्यङ्ग्यध्वनिः रसादिध्वनिः। अत्र काव्यप्रकाशकारो मम्मटः अभिधामूलध्वनिं द्विधा विभजते। असंलक्ष्यक्रमव्यङ्ग्यः संलक्ष्यक्रमव्यङ्ग्यभेदेन
तत्र संलक्ष्य क्रम व्यंग ध्वनि रसादि ध्वनि इति पदेन व्यपदिश्यते। अर्थात यस्मिन् रसादि रूप व्यंग्यस्य क्रमः असंलक्षितो भवति स असंलक्ष्य क्रम व्यंग ध्वनि भवति। काव्ये रस प्रतीति अवसरे वा वाच्य व्यंगयोः प्रतीतेः क्रमः निश्चितो भवति, परन्तु शीघ्रता कारणात् वाच्य व्यंगयोः प्रतीतेः सः क्रमः न लक्ष्यते। विभावानुभावानां प्रतीतिरेव न रसः, प्रत्युत विभावानुभावानां प्रतीतिः रस प्रतीति कारणम्। विभावादीनां प्रतीतेरनन्तरं रसादि प्रतीतिर्जायते, अतः रसादि प्रतीतौ क्रमस्तु अवश्यमेव भवति, किन्तु पत्र शतभेद न्यायेन अर्थात यथा शतं क्रमिकतया स्थापितेषु पत्रेषु सूचिकया भेदनं क्रियते तर्हि सर्वेषु पत्रेषु समानतया एव छिद्रः जायते, किन्तु कस्मिन् पत्रे प्रथमं सूचिका प्रवेशः इति निर्धारयितुं न शक्यते। यथा तथैव वाच्यव्यङ्गयोः प्रतीतौ क्रमसत्वादपि क्रमशः निर्धारयितुं क्रमः न शक्यते। अतोऽयं रसादिध्वनिः असंलक्ष्य क्रम व्यंग ध्वनि पदेन व्यपदेश भाग भवति सूरि संसदि। असंलक्ष्य क्रम व्यंग ध्वनि भेदाः। अयम् असंलक्ष्य क्रम व्यंग ध्वनिः अनेकधा भवति इति मम्मटः वर्णयति। यथा रसभाव तदाभास भावशान्त्यादिरक्रमः भिन्नो रसाद्यलङ्कारात् अलङ्कार्यतया स्थितः। अर्थात काव्ये यत्र ध्वनिः अलङ्कार्यतया प्रधानतया स्थितो भवति तत्र रसः श्रृंगारादयः भावाः देवादि विषयक रति प्रधानाः रसाभासाः भावाभासाः भावशान्तिः तथा च आदिपदेन भावोदयः भावशान्तिः भावसन्धिः भावसबलता च भवन्ति। पुनश्च यत्र वाच्यार्थापेक्षया ध्वनेः गौणता तिष्ठति तदा रसवत् प्रेय ऊर्जस्विन् समाहिता अलङ्काराः भवन्ति। अमुमेव सन्दर्भं मम्मटः प्रपञ्चयति। आदिग्रहणात् भावोदय भावसन्धि भावसबलत्वानि प्रधानतया यत्र स्थितो रसादिस्तत्रालङ्कार्यः यथोदाहरिष्यते। अन्यत्र तु प्रधाने वाक्यार्थे यत्राङ्गभूतो रसादिः तत्र गुणीभूत व्यङ्गे रसवत् प्रेय ऊर्जस्वी समाहितादयो अलङ्काराः ते च गुणीभूत व्यङ्ग्याभिधाने उदाहरिष्यन्ते। भावार्थोऽयम् अस्याः मम्मटवृत्तेः यत्र रसादिः प्रधानतया वाच्यापेक्षया काव्ये समुपतिष्ठते तत्र रसादिः, किन्तु यत्र अयमेव रसादिः स्वयं गुणीभूय तिष्ठति तदपेक्षया च वाच्यार्थ एव प्रधानतया संतिष्ठते तर्हि अस्यां दशायां रसादिः अंगभूतो जायते वाच्यार्थस्य। अतोऽयं रसादिः अलङ्कारत्वरूपेण परिणमते। रसस्वरूपम् इदानीं भवतां समेषां पुरस्तात् उपस्थाप्यते। इत्थं मम्मटाचार्यः वाच्यार्थापेक्षया व्यङ्ग्यस्य प्रधानता दशायां रसादिः भवति अप्रधानता दशायां च अलङ्काराः इति निरूप्य इदानीम् असंलक्ष्य क्रम व्यङ्ग्यध्वनेः भेदान् क्रमशः निरूपयति। तेषु भेदेषु प्रथमः रसो वर्तते, अतः मम्मटः रसस्वरूपं निरूपयति। यथा कारणान्यथ कार्याणि सहकारीणि यानि च रत्यादेः स्थायिनो लोके तानि चेन्नाट्यकाव्ययोः विभावा अनुभावास्तत् कथ्यन्ते व्यभिचारिणः व्यक्तः सतैर्विभावाद्यैः स्थायी भावो रसः स्मृतः। लोके अर्थात लोकव्यवहारे रत्यादेः स्थायी भावस्य यानि कारणानि कार्याणि सहकारीणि वर्तन्ते तान्येव यदा नाट्ये रूपकादिषु काव्ये महाकाव्यादि विषयेषु वा प्रयुज्यन्ते तदा ते नामान्तराणि धारयन्ति। विभावाः अनुभावाः व्यभिचारिणः पदवाच्यानि भवन्ति इत्यर्थः। लोकव्यवहारगतायाः रतेः यत् कारणं तन्नाट्ये काव्ये विभावपदं धारयति। लोकव्यवहारगतायाः रतेः यत् कार्यं तन्नाट्ये काव्ये च अनुभावपदं धारयति। इत्थमेव लोकव्यवहारगतायाः रतेः यः सहकारी भावः स एव नाट्ये काव्ये व्यभिचारी पदं धारयति। अतः एतैरेव विभावानुभाव संचारी भावैः हृदयगतः स्थायी भावः व्यक्तताम् आयाति। स एव व्यक्तः स्थायी भावः रसपदेन व्यपदिश्यते। इत्थं रसस्वरूपे विज्ञाते कोऽयं विभावः कोऽयम् अनुभावः कश्च संचारी भावः इत्याकारक जिज्ञासा प्रादुर्भवति।
अतः भवतां ज्ञानाय एतेषां स्वरूपं क्रमशः उपस्थाप्यते। विभवाः यथा पूर्वमेव व्याख्यातं यत् रसानुभूतिकारणं विभावपदवाच्यं भवति, अयं विभावः द्विविधो भवति, आलम्बन विभावः उद्दीपन विभावश्चेति। यमालम्ब्य रसोत्पत्तिर्जायते सः आलम्बन विभाव उच्यते। यथा सीतां विलोक्य रामस्य मनसि रामं च दृष्ट्वा सीतायाः मनसि रतिः हृदयगता उत्पद्यते। अतोऽत्र रामविषयिण्याः रतेः कारणं सीता अस्ति, अतः सीता रामस्य रतेः आलम्बनं वर्तते। इत्थमेव सीताविषयिण्याः रतेः कारणं रामो वर्तते, अतः सीतायाः रतेः राम आलम्बनं वर्तते। वस्तुतः नायिका नायिकौ एव आलम्बन रूपेण भवतः पारस्परिकरतेः, किन्तु द्वयोः सत्त्वादपि रतिः हृदयगता उद्भवितुं न शक्नोति यावत् उद्दीपन विभावो न स्यात्। यतोहि नायिका नायकौ यदि भवतः किन्तु स्वगुरुजन समक्षं तर्हि अस्यां दशायां कथं तावत् द्वयोः नायिका नायकयोः हृदयगता रतिः अभिव्यज्येत्। अतः उद्दीपन भावस्य अनिवार्यता भवत्येव। रति उद्भावे उद्दीपनं नाम उद्दिश्य रतिः अभिवर्धते तदेव उद्दीपनं। यथा शरत्कालः, वर्षा ऋतुः, शून्यवासः इत्यादयः। आलम्बनम् उद्दीपनम् इत्यादिकम् एतद्द्वयमपि विभावपदवाच्यं भवति। अमुमेव विभावं विविधा आचार्याः निरूपयन्ति स्वस्वकाव्यशास्त्रग्रन्थे। साहित्यदर्पणे विश्वनाथ विभावं स्पष्टयन् कथयति, रसोद्बोधे विभावाद्याः कारणान्येव ते मताः। अर्थात् रसस्य उद्भवे विभावादयः कारणानि भवन्ति। पुनश्च विभावयति रत्यादीन् आस्वादयोग्यतां नयतीति विभावः। अर्थात् यः हृदयगतं स्थायी भावम् आस्वादयोग्यं करोति सः विभावः। दशरूपककारः धनञ्जयः विभावं निरूपयति यथा जायमानतया तत्र विभावो भावपोषकृत् आलम्बनोद्दीपनत्व प्रभेदेन स च द्विधा अनुभावाः। रत्यादेः स्थायिनः कार्यरूपा अनुभावाः। लोके रतेः यत् कार्यं भवति तदेव नाटके काव्ये वा अनुभावपदेन विदिश्यते। यथा लोकगतायाः रतेः कार्यं चुम्बनमुख निर्वरणादिकम् अस्ति, तथैव नाटकगतायाः काव्यगतायाश्च रते यच्चुम्बनादिकं तदेव अनुभावपदेन विदिश्यते। साहित्यदर्पणकारो विश्वनाथ अनुभावस्वरूपं प्रकाशयति। यथा उद्बुद्धं कारणैः स्वैः स्वैः बहिर्भावं प्रकाशयन् लोके यः कार्यरूपः सोरुभावः काव्यनाट्ययोः। अर्थात् कारणरूपो यः विभावः तस्मिन् विभावे रतिः निहिता भवति, किन्तु सा अन्तर्निहिता रतिः मुखचुम्बनादि कार्यरूपानुभावैः व्यक्ततां याति। इत्थम् अनुभावः शारीरिकं भावं सूचयति। यथा अयं रामः सीता विषयकरतिमान् विशेष कटाक्षादिमत्वात्। अत्र कटाक्षपातेनैव रतिः व्यक्ततां याति। अयं च कटाक्षपातः शारीरिको व्यापारः। व्यभिचारी भावः स्थायी भावस्य रत्यादेः पुष्टौ उपचये वा ये तत्सहचारिणः ते व्यभिचारी भावाः कथ्यन्ते। विविधम् अभिमुखेन रसेषु चरन्तीति व्यभिचारिणः। यथा सागरे कल्लोला उत्तिष्ठन्ति विलीयन्ते तथैव रत्यादेः मध्ये क्षणिकतां दर्शयन्तः व्यभिचारिणः प्रादुर्भवन्ति विलीयन्ते च। आचार्यो धनिकः व्यभिचारिणो लक्षयति। यथा विशेषादाभिमुख्येन चरन्तो व्यभिचारिणः स्थायिनीमग्न निर्मग्नाः कल्लोला इव वारिधौ। इमे व्यभिचारिणः कति संख्याकाः सन्ति इति भवन्तः अग्रे ज्ञास्यन्ति। अत्र संक्षेपमात्रेण व्यभिचारिस्वरूपं प्रकटितम्। इत्थं रसस्वरूपं निरूप्य मम्मटः रसविषयकं भरतमुनेः मतम् उपस्थापयति। भरतमुनेः रससूत्रम् उक्तं हि भरतेन विभावानुभाव व्यभिचारी संयोगाद् रसनिष्पत्तिः। रसनिष्पत्तेः सर्वप्रथमम् उल्लेखः भरतमुनिना स्वनाट्यशास्त्रे कृतः। स एवोल्लेखः रससिद्धान्तस्य आधारभित्तिः अस्ति। भरतमुनेः रससूत्रस्य व्याख्यायाम् अनेके आचार्याः स्व अभिप्रायं प्रकटितवन्तः। तत्परिणामतः उत्पत्तिवादः, अनुमितिवादः, भुक्तिवादः, अभिव्यक्तिवादश्च विचारसरणिं प्राप्ताः। विभावानुभाव व्यभिचारी संयोगात् रसनिष्पत्तिर्जायते
अस्मिन् भरतसूत्रे यः निष्पत्तिः शब्दः प्रयुक्तः तस्य चत्वारो अर्थाः भवन्ति। भट्टलोल्लटस्य मते निष्पत्ति शब्दस्य अर्थः उत्पत्तिः, शङ्कुक मते अनुमितिः, भट्टनायक मते भुक्तिः, अभिनवगुप्त मते अभिव्यक्तिः स्वीकृतो वर्तते। एतेषां भट्टलोल्लट शङ्कुक भट्टनायक अभिनवगुप्तानां व्याख्यायाः सारांशः मम्मटेनापि स्वग्रन्थे अस्मिन् काव्यप्रकाशे समुपस्थापितो वर्तते। भट्टलोल्लटस्य उत्पत्तिवादः। आचार्यो मम्मटः सर्वप्रथमं भट्टलोल्लटस्य उत्पत्तिवादं प्रदर्शयति। विभावैर्ललनोद्यानादिभिः आलम्बनोद्दीपनकारणैः रत्यादिको भावो जनितः अनुभावैः कटाक्षभुजाक्षेपप्रभृतिभिः कार्यैः प्रतीतियोग्यः कृतः व्यभिचारिभिर्निर्वेदादिभिः सहकारिभिः उपचितो मुख्यावृत्त्या रामादौ अनुकार्ये तद्रूपतानुसन्धानान्नर्तकेऽपि प्रतीयमानो रस इति भट्टलोल्लट प्रभृतयः। इदानीं भट्टलोल्लटस्य मतस्य आशयः प्रकाश्यते सरलरीत्या भवतां पुरस्तात्। रत्यादिको भावः ललना उद्यानादिभिः क्रमशः आलम्बनोद्दीपनकारणैः विभावैः जनितः। स च जनितः रत्यादिको भावः कटाक्ष भुजाक्षेप प्रभृतिभिः कार्यैः अनुभावैः प्रतीतियोग्यः कृतः। पुनश्च स एव जनितः रत्यादिको भावः निर्वेदादिभिः व्यभिचारिभिः पुष्टीकृतः। इत्थं स जनितो रत्यादिको भावः मुख्या वृत्त्या मुख्यरूपेण अभिधेया वृत्त्या वा अनुकार्ये रामादौ तदभिनय कर्मकरणात् नर्तकेऽपि प्रतीयमानो रसः। विभावः सीतादिः मुख्यरूपेण रसम् उद्भावयति, अनुभावः तमुत्पन्नं रसं बोधयति परिचाययति वा व्यभिचारी भावश्च तम उत्पन्नं रसं परिपोषयति। अतः स्थायी भावस्य रत्यादिकस्य विभावेन सह सम्बन्धः उत्पाद्योत्पादक रूपः, अनुभावेन सह रत्यादिकस्य स्थायी भावस्य सम्बन्धः गम्य गमक रूपः, व्यभिचारिणा सह रत्यादिकस्य सह सम्बन्धः पोष्य पोषक रूपः। अतो भरतमुनेः रससूत्रे यो हि संयोगः शब्दः प्रयुक्तो वर्तते तस्य त्रयोऽर्थाः जायन्ते। विभावैः सह संयोगः उत्पाद्योत्पादक भावसम्बन्धः, अनुभावैः सह गम्यगमक भावसम्बन्धः, व्यभिचारिभिः सह पोष्य पोषक भावसम्बन्धः। यथात्र संयोग शब्दस्य त्रयोऽर्थाः तथैव निष्पत्ति शब्दस्यापि त्रयोऽर्थाः जायन्ते। विभावैः सह स्थायी भावस्य संयोगे उत्पाद्योत्पादक रूप संबंधे रसस्य निष्पत्ति अर्थात उत्पत्ति भवति। अत्र निष्पत्ति शब्दस्य अर्थ उत्पत्ति भवति। अनुभावैः सह संयोगे गम्य गमक भाव संबंधे रस निष्पत्ति अर्थात प्रतीति भवति। अतोत्र निष्पत्ति शब्दस्य अर्थ प्रतीति भवति। व्यभिचारी भावैः सह संयोगे पोष्य पोषक भाव संबंधे रसस्य निष्पत्ति अर्थात पुष्टि भवति। अतोत्र निष्पत्ति शब्दस्य अर्थ पुष्टि भवति। भट्टलोल्लटस्य रसविषयिणी इयं व्याख्या मीमांसा सिद्धान्तानुसारिणी वर्तते। भट्टलोल्लटस्य मते काचित् न्यूनता अपि वर्तते, सा न्यूनता भवतां पुरस्तात् उपस्थाप्यते। भट्टलोल्लटस्य उत्पत्तिवादेऽस्मिन् न्यूनता द्वयं तिष्ठति। तत्र प्रथमा न्यूनता इयं यत् रसः मुख्यरूपेण अनुकार्ये रामादौ तिष्ठति, गौणरूपेण च नर्तके, किन्तु सामाजिकानां हृदये रसानुभूति कथं जायते इत्यस्य संकेतोऽपि न प्राप्यते अत्र। अतोऽत्र दोषः। पुनश्च अनुकार्यः रामादिः अस्मिन् युगे नास्ति। यदि सः नास्ति तर्हि तदभिनयोऽपि न जायताम्। किं वा यदि रामादेः अनुकार्यस्य अभावेऽपि तदभिनयो जायते तर्हि अस्यां दशायां रामादौ अनुकार्ये रसोत्पत्तिः तत् अविद्यमानात् कथम् उत्पद्येत् इत्यपि दोषः मतेऽस्मिन् प्रतिभाति। अतो रसविषयिणी व्याख्येयं भट्टलोल्लटस्य बहुभ्यः आचार्येभ्यः न रोचते। इदानीं भवतां समेषां पुरस्तात् विषयसङ्ग्रहः क्रियते। भवन्तः वर्तमानेन अनेन पाठेन अनेकान् ज्ञातव्यांशान् ज्ञातवन्तः। सर्वप्रथमं मम्मटः अविवक्षितवाच्यध्वनेः लक्षणामूलध्वनेः द्वौ भेदौ प्रस्तौति। अविवक्षितवाच्यो यस्तत्र वाच्यं भवेद्ध्वनौ अर्थान्तरे संक्रमितम् अत्यन्तं वा तिरस्कृतम्। तत्र अर्थान्तर संक्रमित वाच्य ध्वनि यह वर्तते तस्य उदाहरणं मम्मटः प्रस्तौति। त्वामस्मि वच्मि विदुषां समवायो तत्र तिष्ठति आत्मीयामतिमास्थाय स्थितिमत्र विदेहित। अत्र वच्मि इति यत् पदं वर्तते तत् अर्थान्तरे परिणमते। वच्मि इति पदस्य अर्थ अत्र उपदिशामि जायते। तदनन्तरं भवन्तः
अत्यंत तिरस्कृत वाच्य ध्वनि नामकं भेदमपि पठितवन्तः। उपकृतं बहुतत्र किमुच्यते सुजनता प्रथिता भवता परम विददधीदृशमेव सदा सखे सुखितमास्व ततः सरदां सतम्। अत्र सुजनता दुर्जनता रूपे तिरस्कृतिं भजते। अत्र अत्यंत तिरस्कृत वाच्य ध्वनि नामकः भेदः वर्तते। तदनन्तरं ममटः अभिधामूलध्वनेः यथा भेदं करोति तथापि भवन्तः पठितवन्तः। विवक्षितं चान्य परं वाच्यं यत्रा परस्तु सः कोप्यलक्ष्य क्रम व्यंग्यो लक्ष्य व्यंग क्रमः परः। अर्थात विवक्षित वाच्य ध्वनेः द्वौ भेदौ असंलक्ष्य क्रम व्यंग्य ध्वनि संलक्ष्य क्रम व्यंग्य ध्वनि। तत्र असंलक्ष्य क्रम व्यंग्य ध्वनि यः वर्तते सः रसादि ध्वनि वर्तते। रसादि ध्वनेः ये भेदाः वर्तन्ते तान् भेदान् अपि भवन्तः ममटानुसारं पठितवन्तः। तदनन्तरं ममटः रसस्वरूपं प्रस्तौति। कारणान्यथ कार्याणि सहकारीणि यानि च रत्यादेः स्थायिनो लोके तानि चेन्नाट्यकाव्ययोः विभावा अनुभावा तत् कथ्यन्ते व्यभिचारिणः व्यक्तः सतैर्विभावाद्यैः स्थायी भावो रसः स्मृतः। इत्थं भवन्तः रसस्वरूपं ज्ञातवन्तः। तदनन्तरं आचार्य भरतः सर्वप्रथमं रसस्वरूपं यथा प्रतिपादयति तथा भवन्तः पठितवन्तः। विभावानुभाव व्यभिचारि संयोगात् रसनिष्पत्तिः इति व्याख्यानं वर्तते आचार्यस्य भरतमुनेः। तदनन्तरं भरतमुनेः एतस्मिन् रससूत्रे यावन्तः व्याख्याकर्तारः स्वकीयां व्याख्यां कृतवन्तः तेषु यः प्रथमः वादः वर्तते रससम्मतः भट्टलोल्लटस्य उत्पत्तिवादः तम उत्पत्तिवाद सिद्धान्तमपि भवन्तः ज्ञातवन्तः। तत्र या न्यूनता वर्तते तां न्यूनतामपि भवन्तः प्रस्तुतेऽस्मिन् पाठे पठितवन्तः ज्ञातवन्तश्च। इत्थं वर्णनेन प्रस्तुतपाठोऽयं समाप्तिमेति। धन्यवादः।